गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। अस्माभिः कश्चन विचारः क्रियते। अवस्थाविषये ते मूलाविद्यावादिनां पक्षे सुषुप्तौ वृत्तिरस्ति इति ते मन्यन्ते। तत् किं कारणं तथा ते मन्यन्ते, तदर्थमेव अत्र विचारः क्रियते। अस्मत् प्रक्रियातः तेषां प्रक्रियायां कश्चन भेदो अस्ति। तत् भेदनिमित्तमेव सुषुप्तिविषयक तेषां बुद्धिः अन्यादृशी अस्ति, अस्मत्तः अन्यादृशी अस्ति। ते अवस्थाः जाग्रद्दृष्ट्या पश्यन्ति। अत एव जाग्रत् तत्पूर्वमुक्तं तत् किञ्चित् उक्त्वा अग्रे गच्छामि। जाग्रदवस्थायां स्थित्वा विचारं कुर्वन्ति। जाग्रत् प्रमातृरूपेण स्थित्वा जाग्रदवस्थां सत्यं मत्वा, सत्यमित्युक्ते यत्र आत्मा अस्ति तद् सदा अस्ति इति मन्यते। तदा सदा अस्ति इति मन्यते। यत् सदा अस्ति इत्युक्ते तस्य व्यभिचारो नास्ति। सत्यत्वं नाम किम्? अव्यभिचारी सत्यमुच्यते। एवं किल? यो अनुभवः अस्मात् अपगच्छति स अनित्यमुच्यते, मिथ्या उच्यते। यो अनुभवः नापगच्छति, अपनेतुं न शक्यते, निषेद्धुं न शक्यते, व्यभिचारी न भवति, सदा भवति, तत् सत्यमेव। जाग्रदवस्थायां स्थित्वा यदा विचारं करोति, जाग्रदवस्था कदाचिदपि अपगतः इति कस्यचिदपि न भाति। जाग्रदवस्थायां स्थित्वा यदा विचारं करोति, स्वप्नः आयाति गच्छति इति भाति, सुषुप्तिः आयाति गच्छति, जाग्रतवस्था तु कदाचित् नापगच्छति इति एवं भाति। किं कारणम्? अत्रैव अस्मीति। तदेव कारणं। जाग्रदवस्थायां स्थित्वा अहं जाग्रदवस्थां सदा अपि पश्यामि, कदाचिदपि व्यभिचरन्तीं न पश्यामि। व्यभिचरन्तीं नाम अपगच्छन्तीं कदापि न पश्यामि, सदा वर्तते एव। कुतः? अस्मिन्नेव स्थितश्चेत्, अस्मिन्नेव जाग्रदवस्था अभिमानी भूत्वा अस्मिन्नेव स्थितश्चेत् सदा अव्यभिचारी अनिषिद्धः एव भाति। सहजमेव। तत्र न चित्रं नो वण्डर्। न चित्रं तथा भाने चित्रं नास्ति, आश्चर्यं नास्ति। ते स्वप्नं जाग्रत् मनसा एव कल्पितं मन्यन्ते। जाग्रदवस्थान्तर्गतः इत्युक्ते जाग्रदवस्थायां जाग्रद्देहः जाग्रत् प्रपञ्चो अस्ति, जाग्रद् इन्द्रियाणि अपि कार्यं न कुर्वन्ति इति मन्यन्ते। यद्यपि अत्र भेदं पश्य, स्थूलदेहस्तु प्रपञ्चे वर्तते, प्राणोऽपि प्रपञ्चे वर्तते इति मन्यन्ते। किन्तु मनः विषये मनः स्वप्नं गच्छति, इन्द्रियाणि गच्छन्ति न वा? ते मन्यन्ते इन्द्रियाणि तु देहमूलकमेव इन्द्रियाणि व्याप्रियन्ते, देहमाश्रित्यैव इन्द्रियाणि व्याप्रियन्ते। देहस्य त्यक्तत्वात्, जाग्रद्देहस्य त्यक्तत्वात् जाग्रदिन्द्रियाणि अपि जाग्रति एव त्यक्त्वा गच्छति इति मन्यन्ते। ते मन्यन्ते स्वप्ने दृश्यमानपदार्थाः मनःकल्पिताः न तु इन्द्रियगोचराः इति मन्यन्ते। ते मन्यन्ते स्वप्नगतपदार्थाः न इन्द्रियगोचराः, केवलं मनःकल्पिताः। अस्मत् प्रक्रियायां तु यथा जाग्रदवस्थायां तथैव सर्वांशेन स्वप्नेऽपि तथैव वर्तते। तत्रापि स्थूलदेहो अस्ति। ते मन्यन्ते स्वप्ने स्थूलदेहो नास्ति, स्वप्ने इन्द्रियाणि न सन्ति।
नास्ति स्वप्ने स्थूलदेहो नास्ति, स्वप्ने इन्द्रियाणि न सन्ति, स्वप्ने पदार्थाः न सन्ति, स्वप्ने पदार्थो नास्ति, पंचभूतानि न सन्ति, केवलं कल्पितपदार्थान् पश्यति, मनः कल्पितानेव पश्यति इति मन्यन्ते। एतत् सर्वं तु स्वप्नात् उत्थितस्य कल्पना इव। एवं किल वयं मन्यामहे अस्मत् प्रक्रियानुगुण्येन स्वप्नं यदा जाग्रद्दृष्ट्या पश्यति, स्वप्नात् उत्थितः प्रबुद्धः सन् एवं पश्यति, तदा मन्यते स्वप्नप्रपञ्चः केवलं मनः कल्पित एव, तत्र पदार्थो वास्तविकपदार्थो नास्ति। अन्येपि ये जनाः स्वप्नान्तर्गताः मादृशाः अन्ये जीवाः सन्ति, अन्ये पुरुषाः जीवाः सन्ति, अन्ये मनुष्याः, ते मनः कल्पिताः इति मन्यन्ते। किं कारणं? जाग्रद्दृष्ट्या। जाग्रद्दृष्ट्या इत्युक्ते स्वप्नात् उत्थितः सन् जाग्रत् प्रमाता सन् तथा मन्यते। वयं मन्यामहे स्वप्नं स्वप्नदृष्ट्या दृष्टे सति स्वप्नमपि जागरितवदेव भाति, केनचिदपि अंशेन भेदो नास्ति, केनचिदपि अंशेन भेदो नास्ति, सर्वांशेन समानः। यथा अत्र स्थूलदेहो भवति तत्रैव स्थूलदेहः, यथात्र इन्द्रियैः विषयवेदनं भवति तत्रापि इन्द्रियैः विषयवेदनं भवति, यथात्र विषयाः सन्ति तत्रापि विषयाः सन्ति। जाग्रदवस्थायां यथा भवति तथा स्वप्ने इति सर्वा अपि अवस्था तत्तद्दृष्ट्या पश्येत् अस्माकं नियमः। एका अवस्था अन्यदृष्ट्या दृष्टे सति स मिथ्या भाति। तथा चेत् जागरितमपि स्वप्नदृष्ट्या द्रष्टव्यमासीत्, किन्तु ते जागरितदृष्ट्या स्वप्नं पश्यन्ति, जागरितदृष्ट्या सुषुप् पश्यन्ति, जागरितं तु जागरितदृष्ट्या पश्यन्ति। भेदः अवगतः? जागरितं तु जागरितदृष्ट्या पश्यन्ति, स्वप्नं जागरितदृष्ट्या, सुषुप्तिमपि जागरितदृष्ट्या। अस्मात् कारणात् जागरितं सत्यं भाति, अन्यावस्थाः कल्पिताः, अन्यावस्थाः कल्पिताः भान्ति। स्वप्नावस्था कल्पितः। सुषुप्तौ किमस्ति? सुषुप्तौ जाग्रत् मनः नास्ति, जाग्रत् मनः इन्द्रियाणि एतत् सर्वं विलीनं भवति। विलीनं भवति इत्युक्ते एतत् सर्वं नास्ति इत्युक्ते एतत् सर्वम् एकीभूय बीजभावङ्गता भवन्ति, बीजभावङ्गतो भवति। एतत् सर्वं बीजभावङ्गतो गतं सत् तत्र किम् एकः एव प्रत्ययो भवति इति मन्यन्ते। सुषुप्तौ प्रत्ययः अस्ति, अहं न किञ्चित् जानामि इति अनुभवो अस्ति इति मन्यन्ते। अहं न किञ्चित् जानामि, अहमस्मि किन्तु न किञ्चित् जानामि एतादृश अनुभवः अस्ति इति मन्यते। तत्र अहं न किञ्चित् जानामि इति अनुभवः यद्यस्ति सोऽपि जाग्रद्दृष्ट्या कल्पित एव। सुषुप्तिं प्रबुद्ध्य उत्थाय जागरितदृष्ट्या यदा स्मरति तदा तथा भाति, किन्तु सुषुप्तिदृष्ट्या न कश्चन प्रत्ययो अस्ति, तत्र वृत्तिरेव नास्ति, सर्ववृत्तिरहितः अद्वितीय एव अस्ति। अस्तु, एवं सांख्यैः तुलनां कुर्वन् केन अंशेन सांख्यात् एते भिद्यन्ते, केन अंशेन एते मूलाविद्यावादिनः सांख्यप्रक्रियातः भिद्यन्ते, कस्मिन् अंशे ते स्वकीयवैशिष्ट्यं धारयन्ति, कस्मिन् अंशे तेषां वैशिष्ट्यमस्ति इति ज्ञानाय वेदनाय तत् सांख्यप्रक्रियातो तुलयामि। सांख्याः प्रकृतिः सदा भवति, प्रकृतेः परिणामः एव जाग्रदवस्था स्वप्नावस्था नाम प्रपञ्चः।
ते मूलाविद्यावादिनः तत् प्रकृतेः परिणाममेव अध्यासं मन्यन्ते, प्रकृतेः परिणाममेव अध्यासं मन्यन्ते। तत्र ज्ञानरूपेण परिणामः, पदार्थरूपेण परिणामः उभयमपि ते मन्यन्ते साङ्ख्याः। साङ्ख्याः प्रकृतौ त्रिगुणाः सन्ति, प्रकृतौ त्रिगुणाः सन्ति, किन्तु ते त्रिगुणाः साम्यावस्थायां भवन्ति इति साङ्ख्याः मन्यन्ते। साम्यावस्था इत्युक्ते त्रिगुणानां विविध अंशेन संयोजनं नास्ति। विविध अंशेन मीन्स् जॉइनिंग इन वेरियस कॉम्बिनेशन इन वेरियस पार्ट्स। विविध अंशेषु यदा संयोगो भवति विविध पदार्थाः जायन्ते। सत्वगुणस्य कश्चन अंशः, रजोगुणस्य कश्चन अंशः, तमोगुणस्य कश्चन अंशः, येषां त्रयाणां विविध अंशेषु, विविध अंश मीन्स् इन् वेरियस् डिग्रीस्, विविध अंशेषु यदा तेषां संयोगो भवति एकस्मात् पदार्थात् अन्यः पदार्थः, एकस्मात् अन्यः पदार्थः कथं भिद्यते, एकस्मात् पदार्थात् अन्यः पदार्थः कथं भिद्यते? गुणवशादेव, गुणानां परिमाणवशात्। कस्मिन्नपि एकस्मिन् पदार्थे गुणानां परिमाणः एकविधो भवति, अन्यस्मिन् किञ्चित् अन्यविधः, अन्यपरिमाणेषु। सत्वरजस्तमोगुणाः विविध अंशेषु एकैकस्मिन् पदार्थे भवन्ति। तत्तत् अंशेषु तत्तत् परिमाणेन, विविध परिमाणेन, एकस्मिन् पदार्थे येन परिमाणेन त्रिगुणाः सन्ति, अन्यस्मिन् परिमाणे तेनैव परिमाणेन न भवन्ति, किन्तु अन्यपरिमाणे भवन्ति इति पदार्थात् पदार्थं भिद्यते। अस्तु, एवं तत्र सत्वगुणात् मनः जायते, साङ्ख्यानां प्रक्रिया। अतएव सत्वगुणात् ज्ञानं भवति, रजोगुणात् क्रिया भवति, तमोगुणात् पदार्थाः जायन्ते। एवं सत्वगुणं तु ज्ञानाध्यासः, तमोगुणेन पदार्थाः जायन्ते। एवं मत्वा ते मन्यन्ते अर्थाध्यासः तत्र पदार्थोऽपि प्रकृतितः पदार्थोऽपि जायते, ज्ञानमपि जायते। साङ्ख्याः मन्यन्ते प्रकृतितः एव ज्ञानं जायते। ज्ञानमित्युक्ते आध्यात्मिकम्, इन्द्रियमनांसि आध्यात्मिकज्ञानं जायते, आदिभौतिकञ्च पदार्थाः जायन्ते। एताम् एव साङ्ख्यप्रक्रियां गृहीत्वा आदाय मूलाविद्यावादिनो मन्यन्ते ज्ञानाध्यासः अर्थाध्यासः प्रकृतेः परिणामौ एव। ज्ञानाध्यासोऽपि प्रकृतेः परिणामः, अर्थाध्यासोऽपि प्रकृतेः परिणामः। प्रकृतेः परिणाममेव अध्यासं मन्यन्ते। यदि अध्यासे एव जाग्रदवस्था स्वप्नावस्था उभे अपि भवतः, अवस्था इति स्त्रीलिङ्गशब्दः इति उभे वदामि। जाग्रदवस्था स्वप्नावस्था इति उभे अपि प्रकृतिपरिणामभूतौ। यदा प्रकृतिः अपरिणता तिष्ठति, अपरिणता अध्यासात् पूर्वम् अपरिणता भवति, अध्यासात् पूर्वम् अपरिणता भवति। मूलाविद्यावादिनां प्रक्रिया बहुवंशेन साङ्ख्यम् एव साङ्ख्येनैव साम्यं वहति। बहुवंशेन साङ्ख्येनैव साम्यं वहति। बहुवंशेषु कतिपय अंशेषु एव, अत एव साङ्ख्यप्रक्रियां गृहीत्वा कतिपय अंशेषु भेदं कृत्वा तैरादृता तेषां प्रक्रिया। साङ्ख्यानां प्रक्रिया एव वेदान्तत्वेन किञ्चित् परिणामपूर्वकं वैदान्तिकत्वेन आदृता।
वैदान्तिकत्वेन प्रक्रिया आदृता। एवमेव पश्य। अत एव यदा योगप्रक्रियाभ्यां तुलनां कुर्मः तदा मूलाविद्या स्पष्टं ज्ञायते। पश्य। तर्हि अध्यासात् पूर्वं किं भवति? प्रकृतिः सस्वरूपे तिष्ठति। प्रकृति अपरिणता स्वस्वरूपे तिष्ठति। अतएव सा प्रकृतिरेव माया उच्यते। प्रकृतिप्रत्ययः मायाप्रत्ययः इति वदन्ति एते। न केवलं मायाप्रत्ययरूपा किन्तु पदार्थरूपा च। प्रत्ययरूपा पदार्थरूपा। कुतः? तदेव उच्यते भावरूप इति। मूला सांख्याः मन्यन्ते प्रकृतिस्तु पदार्थरूपा। प्रकृतिः पदार्थरूप इव। अतएव सांख्यानां पदार्थरूपं गृहीत्वा भावरूपं मन्यन्ते। प्रत्ययरूपमपि मन्यन्ते वेदान्तिनाम् अनुगुण्येन। प्रत्ययरूपमपि। अत एव सुषुप्तौ न किञ्चिदवेदिशम् अहम् इदानीं न किञ्चित् जानामि आत्मानं वा अन्यं वा न किञ्चित् जानामि इति। पश्य, सुषुप्तौ एवं प्रत्ययः अस्ति किल। तेषां पक्षे सुषुप्तौ अहं प्रपञ्चं न जानामि, आत्मतो अतिरिक्तं न किञ्चित् जानामि, आत्मानमपि न जानामि इत्येवं प्रत्ययो भवति। पश्य मूलाविद्यानिरासे श्रीचरणैरुक्तं न किञ्चित् जानामि प्रपञ्चमपि जानामि आत्मानमपि न जानामि ईदृशः प्रत्ययः न कस्यचित् भवति। तादृशः प्रत्ययः एव न भवति। तादृशप्रत्ययो भवति किम्? जगदपि न जानामि आत्मानमपि न जानामि न किञ्चिदपि जानामि इत्येवं प्रत्ययो भवति किम्? यदि प्रत्ययः भवति चेत् प्रत्ययमेव जानाति। न किञ्चित् जानामि इति कथं प्रत्ययो भवति? न किञ्चित् जानामि न किञ्चित् वेद्मि इति प्रत्ययः न कस्यचित् जायते। स एव प्रत्ययः। स एव प्रत्ययः। यदि न किञ्चित् जानामि न किञ्चित् जानन् अहमस्मि इत्युक्ते स एव प्रत्ययः। अतएव सुषुप्तौ प्रत्ययः अस्ति इति जाग्रद्दृष्ट्या कल्प्यमानः एव। ते पुनः पुनः असकृत् सदा सर्वदा जाग्रद्दृष्ट्यैव पश्यन्ति। स एव दोषः तेषां। महान् दोषः, न तु सामान्यदोषः। वेदान्तविरुद्धः साङ्ख्यानाम् अनुकूलः। इयं प्रक्रिया वेदान्तविरुद्धः साङ्ख्यानाम् अनुकूला प्रक्रिया। पश्य, अत एव प्रकृतेः परिणामः एव अध्यासः। प्रकृतेः परिणामः एव जाग्रदवस्था, स्वप्नावस्था अथवा अध्यासः। किन्तु प्रकृतिः यदा अपरिणता तिष्ठति, प्रकृतिः यदा अपरिणता तिष्ठति सुषुप्तौ, तदा किं भवति? प्रकृतिप्रत्ययरूपेण भवति, पदार्थरूपेण च भवति। अत एव उच्यते भवरूपा इति। स एव मूलाविद्या उच्यते। भावरूपत्वात् मूलाविद्या। प्रकृति मूलाविद्ययोः को भेदः? मूलाविद्यावादिनां प्रक्रिया, प्रकृतिः इति सांख्यानां प्रक्रिया। प्रकृतिं ते प्रधानं मन्यन्ते। प्रधानमिति तेषां नाम। केषां? सांख्यानां। सांख्यैः कृतं नाम प्रधानम् इति। तथापि ते अपि प्रकृतिशब्दं प्रकृतिनाम अङ्गीकुर्वन्ति। प्रकृति अथवा प्रधानं। तर्हि प्रकृति सांख्यानामप्यस्ति, वेदान्तिनोपि प्रकृति अङ्गीकुर्वन्ति। माया इति वेदान्तिनां शब्दः सांख्यानां प्रयोगो नास्ति। सामान्यतया मायाशब्दः ते न प्रयुञ्जते। तेषां प्रयोगे नास्ति। ते न प्रयुञ्जते मायाशब्दम्। अस्तु। सो प्रकृतिरेव मूलाविद्या इति मूलाविद्या अथवा माया इति अङ्गीक्रियते। केन भेदेन इत्युक्ते कस्मिन् अंशे भेदम् अङ्गीकृत्य, कस्मिन् अंशे भेदवशात् तामेव प्रकृतिं मूलाविद्याम् अथवा मायां मन्यन्ते मूलाविद्यावादिनः ईश्वराधीनत्वात्। हलो, श्रूयते? तामेव प्रकृतिं
साङ्ख्यानां प्रक्रियायां प्रकृतिः स्वतन्त्रा, किन्तु मूलाविद्यावादिनाम् ईश्वराधीना। चैतन्याधीनत्वादेव मूलाविद्या उच्यते, किन्तु तस्य भावरूपत्वं त्रिगुणात्मकत्वम् अपरिणतत्वं, जगद्रूपेण अपरिणतत्वम्, एतत्त्रयं तु यथावत् साङ्ख्यानामेव गृहीतम्। केवलम् ईश्वराधीनत्व अंशे एव साङ्ख्यात् भिद्यन्ते एते। ईश्वराधीनत्वांशे अवशिष्टं सर्वं यथावत् आदृतम्, अडाप्टेड्, आदृतम् अत्र अडाप्टेड्, यथावत् आदृतम्, एकस्मिन्नेव अंशे भेदं कृत्वा। अस्तु, अत एव जाग्रत्स्वप्ने मनः कल्पिते अथवा परिणामे इति प्रकृतेः परिणामभूते इति एते द्वे अवस्थे एते अनुभूयेते, किन्तु सुषुप्तौ प्रकृतिः अपरिणता तिष्ठति, स एव मूलाविद्या प्रत्ययः। अत एव न किञ्चित् जानामि इति सुषुप्तौ अव्यक्ता प्रकृतिः माया मूलाविद्या इत्यादि शब्दैः तां वदन्ति। सा तु माया प्रत्ययः, अविद्या प्रत्ययः इति वदन्ति। अविद्या प्रत्ययः अत एव ते वदन्ति मनसः प्रत्ययो न भवति। अविद्या मनसः प्रत्ययो न भवति। वयं मन्यामहे अविद्या तु मनः प्रत्ययः एव। अविद्या तु मनः प्रत्ययः, अविद्या इत्युक्ते अध्यासः, अध्यासः मनः प्रत्ययः। ते मन्यन्ते आदौ मनः जातः, तेषां साङ्ख्यानां प्रक्रियानुगुण्येन, मूलाविद्यावादिनः मनसः सृष्टेः पूर्वं प्रकृतिरासीत् मूलाविद्यानाम्ना अथवा प्रत्ययनाम्ना। प्रकृतेः परिणामः, मूलाविद्यायाः परिणामरूपेण मनः जायते, मनसि प्रत्ययो जायते, अध्यासप्रत्ययः। मनः कथं जायते? मनस्तु ईश्वरसृष्ट्या जायते। मनः इत्युक्ते प्रकृतिः, प्रपञ्चः, प्रपञ्चाकारेण जायते, तत्र मनः अपि जायते, मनसि प्रत्ययो जायते, स अध्यासो नाम। एतत् मनसि कृत्वा एतत् किमर्थं वदामि इत्युक्ते इंटरनेट मध्ये अत्र एवं मूलाविद्याम् अधिकृत्य अस्मत् प्रक्रियायाः तुलनां कुर्वन्तः ते चर्चां कुर्वन्ति। ते असकृत् एतदेव वदन्ति, यदि मूलाविद्या यदि अध्यास एव विद्या, यदि अविद्या नाम मनः प्रत्ययः एव, एते अस्मत् पक्षीयाः सच्चिदानन्दस्वामिनाम् अनुयायिनः अविद्या तु मनसः प्रत्ययः एव इति मन्यन्ते। मनसः प्रत्ययः एव, अध्यासो नाम मिथ्याप्रत्ययः इति मनसः प्रत्ययः एव। अत एव एते मनसः प्रत्ययः मिथ्याप्रत्ययः एव विद्या इति अस्मज्जनाः मन्यन्ते। ते मन्यन्ते मनः कथं जातं, मनः कथम् उत्पन्नं, मनसि उत्पन्न प्रत्ययः अविद्या भवति खलु, मनः कथम् उत्पन्नम् इति पृच्छन्ति। कुतः? तेषां प्रक्रिया साङ्ख्यानाम् अनुगुणा। मनः जायते, जगज्जायते, जगदपि पृथक् अस्ति, मनः अपि पृथक् अस्ति, तस्मिन् मनसि अध्यासो भवति एवं मन्यन्ते। जगदन्तर्गतः अध्यासः एवं मन्यन्ते। जगदन्तर्गतः वैयक्तिक अध्यासस्तु वैयक्तिक एव। अस्मत् देहे आत्मप्रत्ययं करोति तावन्मात्रम् अध्यासः। देह इन्द्रिय प्राणेषु मनस्सु च देह इन्द्रिय प्राण मनस्सु आत्मबुद्धिं करोति तावन्मात्रम् अध्यासः। देहः इन्द्रियाणि प्राणः मनः एतत् सर्वं तु सृष्टौ वर्तते, जगदन्तर्गतः। जगत्तु ईश्वरसृष्टिः। पंचदशी प्रक्रियायां जगत्तु ईश्वरसृष्टिः अथवा पंचपादिका प्रक्रियायाम् अर्थाध्यासः। पंचपादिका प्रक्रियानुगुण्येन अर्थाध्यासो भवति। पंचदशी प्रक्रियायाम् ईश्वरसृष्टिर्भवति। ईश्वरसृष्टिः पदार्थत्वेन भवति, जीवसृष्टिः ज्ञानत्वेन भवति। ईश्वरसृष्टिः पदार्थः अर्थाध्यास एव, जीवसृष्टिः ज्ञानमात्रमिति पंचदशी प्रक्रिया। एवं
अत एव ईश्वरः आदौ सृजति, ईश्वरः देह इन्द्रिय मनांसि पंचभूतसमेतं जगत्समेतं जगत्सहितम् अस्मत् देह इन्द्रिय मनांसि सृजति। कथं? पूर्वकर्मानुगुण्येन। अस्मत् पूर्वकर्मानुगुण्येन ईश्वरः देह इन्द्रिय प्राणमनांसि सृजति, तस्मिन् आत्मनि अध्यारोपयति जीवः। तर्हि जीवः एव नासीत्, अध्यारोपः कथं भवति? अध्यारोपेणैव जीवो जायते, अध्यारोपेणैव जीवो भवति इत्युक्ते तम् अध्यारोपं कः करोति इति ईश्वरः अध्यारोपं करोति। ईश्वरः अध्यारोपं करोति। अवगतं? पंचदशी प्रक्रियानुगुण्येन ईश्वरः प्रतिसुषुप्तौ प्रत्येकस्मिन् सुषुप्तौ प्रत्येकस्यां सुषुप्तौ यदा जीवः निद्राति अध्यासम् अपनयति। ईश्वरः अध्यासम् अपनयति। यदा जीवः जागरितुमिच्छति ईश्वरः पुनः अध्यासं करोति। रत्नप्रभा टीकायाम् एवमस्ति। मम गुरुः, नाम ग्रहीतुं नेच्छामि, मम रत्नप्रभायाः उपदेष्टा मम गुरुः यदा ऋषिकेशे आसं तेनापि मया पृष्टे सति तेन अयमेव उक्तः ईश्वरः अध्यासं करोति। प्रतिजागरित अवस्थायाः प्रारम्भे ईश्वरः अध्यासं करोति। मनः अपि सृजति, मनसि अध्यासप्रत्ययमपि करोति। अत एव अध्यासप्रत्ययः वैयक्तिकः। अत्र भेदं पश्य। एतत् पूर्वस्मिन् पाठे उक्तं, पुनरपि वदामि। अस्मत् प्रक्रियायाम् अध्यासो नाम न केवलं कर्तृभोक्तृभावः, जीवस्य मनः, इन्द्रियाणि, देहः, पंचभूतः, प्रपञ्चश्च सर्वोऽपि प्रपञ्चः अध्यासजन्य एव। अध्यासं पुरस्कृत्य सर्वे प्रमाणप्रमेयव्यवहाराः। प्रमेयशब्देन किम् आयाति? सर्वमपि जगदायाति। अध्यासं पुरस्कृत्य अध्यासान्तर्गत एव सर्वोऽपि जगत्। तेन यथा सर्वोऽपि स्वप्नप्रपञ्चः स्वप्नप्रत्ययान्तर्गतः, अस्मत् प्रक्रियायां यदा सर्वोऽपि स्वप्नप्रपञ्चः स्वप्नप्रत्ययान्तर्गतः, एवमेव मिथ्याप्रत्ययान्तर्गतः एव सर्वोऽपि जगत्। सर्वमपि जगत् मिथ्याप्रत्ययान्तर्गत एव। न केवलं वैयक्तिकजीवभावः, तत्र किञ्चित् व्यवहारदृष्ट्या भेदः कर्तुं शक्यते। यथा पत्रस्य पत्रपार्श्ववत्, पत्रस्य उभे पार्श्वे स्तः। एवं बाह्यजगत् आदिभौतिकं जगत् एकं पार्श्वम्, आध्यात्मिकं जगत् जीवः अन्य पार्श्वम्। एवं पार्श्वद्वयमस्ति, मुखद्वयं, किन्तु उभयमपि आदिभौतिकं नाम इदं रूपजगत्, अहं रूपजीवः, अहं प्रत्ययरूप जीवः, इदं प्रत्ययरूप जगत्। उभयमपि युगपदेव उत्पद्येते, युगपदेव विलीने भवतः। उभयमपि युगपदेव विलीनं भवति, युगपदेव आयाति। अत एव उभे अति वक्तुं न शक्यते, एकस्यैव भागद्वयमेव। अत एव एतत् सर्वं मिलित्य मिथ्याप्रत्ययान्तर्गतम् अध्यासं पुरस्कृत्य सर्वे प्रमाणप्रमेयव्यवहाराः। प्रमेयं नाम सर्वमपि जगत्। ते मन्यन्ते जगत् नाध्यासः, जगत् ईश्वरसृष्टि अथवा पंचपादिका प्रक्रियायाम् अर्थाध्यासः इति मन्यन्ते। पंचदशी प्रक्रियायां जगत् नाध्यासः, जीवभावः एव अध्यासः। मीन्स् ज्ञानाध्यास एव, अहं प्रत्यय एव अध्यासः। एवम् अध्यासः। सुषुप्तौ किं भवति? प्रकृतिः अपरिणता तिष्ठति। प्रलयकाले अपि अपरिणता तिष्ठति इति सप्रत्यय। अत एव सुषुप्तौ अविद्याप्रत्ययः, मूलाविद्याप्रत्ययः, मायाप्रत्ययो भवति।
अत एव प्रत्ययौ द्विविधौ इति मूलाविद्यावादिनो मन्यन्ते। एकः मनसः प्रत्ययः, द्वितीयश्च मनोरहितः प्रपञ्चरहितः अव्यक्तरूपोऽपि प्रत्ययः। अव्यक्तरूपोऽपि प्रत्ययः तत् मायाप्रत्ययः अथवा अविद्याप्रत्ययः मूलाविद्याप्रत्ययः इति मन्यन्ते। वयं तु प्रत्ययस्तु मनसः एव प्रत्ययः, मनसः अतिरिक्तो प्रत्ययो नास्ति। प्रत्ययः सर्वोऽपि प्रत्ययः मनः उभाव प्रत्ययः मनः उभे अपि समानार्थके। प्रत्ययः मनः अथवा बुद्धिः एतत् सर्वमपि एकमेव, तत्र भेदो नास्ति। अत एव सुषुप्तिरपि मनसः एव कल्पितं। सुषुप्तिः यदा अवस्थां मन्यामहे मनसः कल्पनमेव। अत एव यदा जाग्रद्दृष्ट्या पश्यति सुषुप्तिम् अवस्थात्वेन कल्पयति, मनसः प्रत्ययत्वेन कल्पयामः, तदा सुषुप्तिरवस्था भवति। यदा जागरितं त्यक्त्वा सुषुप्तिं पश्यति साक्षात् अनुभवः, तत्र प्रत्ययो नास्ति। सुषुप्तिं साक्षात् अनुभवरूपेण पश्यति, तत्र स्थित्वा अनुभवरूपेण इत्युक्ते न तु बाह्यात् न पश्यति, मनोदृष्ट्या जाग्रद्दृष्ट्या मनोदृष्ट्या प्रत्ययदृष्ट्या मनोदृष्ट्या जाग्रद्दृष्ट्या अथवा प्रत्ययदृष्ट्या न पश्यति, प्रत्ययं विहाय स्वयं सुषुप्तिर्भूत्वा पश्यति। स्वयं सुषुप्तिर्भूत्वा इत्युक्ते अद्वितीयमेव। तत्र आत्मनि भेदो नास्ति, प्रत्ययो नास्ति, ज्ञातृज्ञेयभेदो नास्ति। स्वयम् एक एव चिन्मात्रमेव तिष्ठति। अत एव सुषुप्तिः अद्वितीयमेव, तत्र प्रत्ययो नास्ति। ते मन्यन्ते यद्यपि मनसः प्रत्ययो नास्ति, इन्द्रियाणि न सन्ति, मनः नास्ति, तथापि प्रत्ययो अस्ति। मनसः अभावे प्रत्ययः कथं? मनसः अभावे प्रत्ययः कथं? मनसः अभावे माया प्रत्ययः। एतत्तु अस्मत् प्रक्रियावादिनः नावगच्छन्ति। एते सांख्यानां प्रक्रियाम् आदृत्य मीन्स् हैविंग अडाप्टेड एवं मन्यन्ते मूलविद्यावादिनः। एतत् सर्वम् एते नावगच्छन्ति। अहम् एतत् सर्वं विस्तरेण विज्ञाय पूर्वम् एतद् अयमेव अपाठयम्। इदे पाठ हेळुत्तिद्दे, अत एव सम्यक् जानामि अहम्। प्रत्ययः मनसः अतिरिक्तप्रत्ययो नास्ति, मनः एव प्रत्ययः। अत एव जाग्रद्दृष्ट्या सुषुप्तिः कल्प्यते इत्युक्ते जाग्रत् प्रमाता कल्पयति इति नार्थः। ते मन्यन्ते, यदि अस्मत् प्रक्रियावादिनः एवं मन्यन्ते, जाग्रत् प्रपञ्चस्य अभावः, सुषुप्तिम् अव्यक्तम् अथवा अभावं यन्मन्यामहे, अथवा बीजरूपं वा अव्यक्तं वा अभावं वा यन्मन्यामहे, जाग्रदवस्था सापेक्षमेव स अव्यक्तबुद्धिः। जाग्रत् सापेक्षा एव अव्यक्तबुद्धिः। जाग्रत्तुलनयैव तत्र अभावबुद्धिरस्ति। यदि जाग्रदवस्थायाः तुलना नास्ति, तदा प्रत्ययरहितो भवति, निष्प्रत्ययः निर्विकल्पः। विकल्प एव प्रत्ययः उच्यते। विकारः विकल्पः एतत् सर्वं प्रत्ययः एव। विकारो नाम प्रत्ययः, प्रत्ययो नाम विकल्पः, वृत्तिः, एतत् सर्वम् एक समानार्थकौ एव। अत एव निर्विकल्पस्तु अद्वितीयः एव, प्रत्ययो नास्ति। तेषाम् अत्र विरोधो भवति। एकस्मिन् पक्षे निर्विकल्पं मन्यन्ते, पुनरपि प्रत्ययं मन्यन्ते, वृत्तिं मन्यन्ते। निर्विकल्पः मन्यन्ते, पुनरपि वृत्तिं मन्यन्ते। वृत्ति निर्विकल्पः इति परस्परविरुद्धं मन्यन्ते। सुषुप्तिः निर्विकल्पो भवति इति मन्यन्ते, पुनरपि प्रत्ययो अस्ति, तथापि नास्ति। यद्यपि अस्ति, तथापि नास्ति। अस्ति, नास्ति इति एवं परस्परविरोधः बहुत्र दृश्यते। निर्विकल्प इत्युक्ते मनसः प्रत्ययो नास्ति, तथापि प्रत्ययो अस्ति।
अयं परस्परविरुद्धाभ्युपगमः तेषां दृश्यते। एवं परस्परं विरुद्धम् अभ्युपगच्छन्ति। अतः किन्तु अस्मत् प्रक्रियायां सुषुप्तिदृष्ट्यैव जाग्रद्दृष्ट्यैव सुषुप्तिम् अव्यक्तं मन्यामहे। अत एव अव्यक्तं तु जाग्रत् सापेक्षमेव। जाग्रत् सापेक्षम् इत्यनेन ते एवं अन्यथा अवगच्छन्ति। अन्यथा कथम् अवगच्छन्ति? जाग्रत् प्रमात्रा सुषुप्ति अव्यक्तं कल्पितम् इति ते मन्यन्ते, तथा आरोपयन्ति अस्मान्। किन्तु वयं जाग्रत् प्रमाता कल्पयति इति न मन्यामहे। पश्य, जाग्रत् प्रमाता सुषुप्तिम् अथवा अव्यक्तं कल्पयति, सुषुप्त्यवस्थां कल्पयति इति न वदामः। किन्तु यथा जाग्रदवस्था स्वाभाविकी अनादि, तथैव सुषुप्तिप्रत्ययोपि स्वाभाविकी अनादि इति मन्यामहे, न तु जाग्रत् प्रमात्रा कल्पितम्। यदा जाग्रदवस्था प्रत्ययो भवति तेनैव सह जाग्रदवस्था प्रत्ययेन सहैव सुषुप्तिप्रत्ययो जायते, स्वप्नप्रत्ययोपि जायते। जाग्रदवस्था प्रत्ययः, स्वप्नावस्था प्रत्ययः, सुषुप्त्यवस्था प्रत्ययः, प्रत्ययत्रयं वा मन्येत अथवा त्रयं मिलित्वा एकमेव अवस्थात्रयप्रत्ययं वा। एत् अवस्थात्रयप्रत्ययं स्वाभाविकम् अनादिश्च। अवस्थात्रयप्रत्ययः स्वाभाविकः अनादिः, न तु जाग्रत् प्रमात्रा कल्पितः। एते अस्मत् प्रक्रियायां ये स्वाभाविकः अनादिः नैसर्गिकः अनादिः यदुच्यते एतन्नावगम्यते। ते सदापि कार्यं कारणं बुद्ध्यैव पश्यन्ति। कार्यं कारणम् इति कार्यकारणबुद्ध्या पश्यन्तः ते आक्षेपं कुर्वन्ति, किं सुषुप्तिप्रत्ययः जाग्रत् प्रमात्रा कल्पितः इति आक्षेपं कुर्वन्ति। न वयं जागरितप्रमात्रा सुषुप्तिप्रत्ययः कल्प्यते इति नोच्यते, स्वभावेनैव अनुभूयते इत्युच्यते। यथा जागरितप्रत्ययः अनुभूयते तेन तत् सापेक्षमेव जागरितसापेक्षम् इत्येव उच्यते। जागरितसापेक्षः एव सुषुप्तिप्रत्ययः, किन्तु सः इव स्वाभाविकेन नैसर्गिकतया अनादितया एतत् प्रत्ययत्रयं जाग्रत् प्रत्ययं, स्वप्नप्रत्ययः, जाग्रत् प्रत्ययः, सुषुप्तिप्रत्ययः, प्रत्ययत्रयं स्वभावेनैव नैसर्गिकतया अनादितया त्रयमपि अनुभूयते। ओ, समयो जातः। त्रयमपि अनुभूयते। अस्तु, अग्रे अनुवर्तयिष्ये आगामि पाठे। किन्तु एवं त्रयमपि नैसर्गिकः स्वाभाविकः अनादिः यदि अङ्गीक्रियते एतत् सर्वं स्वयमेव स्पष्टं भवति। अत एव जाग्रत् सापेक्षमुच्यते। सापेक्षमित्युक्ते यद्यपि नैसर्गिकः निरन्तरं जाग्रत् सापेक्षमेव सुषुप्तिर्भवति। सापेक्षमित्युक्ते यदा जागरितप्रत्ययो न भवति सुषुप्तिप्रत्ययोपि न भवति। जागरितप्रत्यय सापेक्षमेव सुषुप्ति अवस्था भवति। यदा जागरितावस्था न भवति, अवस्थात्रयमपि न भवति, सुषुप्तिस्तु स्वानुभवरूपमेव अद्वितीयम् इति अस्माकं प्रक्रिया। अस्तु, अवशिष्टं तु एतावत्तु स्पष्टं भाति। ಈಗ अग्रे ऐतरेय अंशेन योजयित्वा अग्रे गच्छामः आगामि पाठे। प्रक्रियायाः तुलना कृता एवमेव। अस्तु, ओम शान्तिः। ओम।